प्रार्थ्य यातकं समदार्थाय भूभारोत्तारणाय च पाण्डवानां हितार्थाय धर्मसंस्थापनाय च कौरवानां विनाशाय दैत्यानां निधनाय च गृहाणार्घ्यं मया दत्तं देवक्या सहितो हरे देवकी सहित श्री गोपालकृष्णाय नमः। इदमर्घ्यम् देवकी गर्भसम्भूत भक्तानां भयप्रदा गृहाणार्घ्यं मया दत्तं देवक्या सहितो हरे देवकी सहित श्री कृष्णाय नमः। इदमर्घ्यम् कृष्णं च बलभद्रं च वसुदेवं च देवकीं नन्दगोपं यशोदां सहितार्घ्यं नमोऽस्ते श्रीकृष्णाय नमः। इदमर्घ्यम् क्षीरोदार्णव सम्भूता त्रिगोत्र समुद्भवा वीरधामरोहिण्या देवक्या सहितो हरे दक्षस्य दुहिता साध्वी रोहिणी नाम नामतः गृहाणरोहिणी देवी दत्तमर्घ्यं नमोऽस्ते श्रीरोहिण्यै नमः। इदमर्घ्यम् श्रावण्यां चासिते पक्षे कृष्णाष्टम्यां निषादरे वर्षपापविशुद्ध्यर्थं गृहाणार्घ्यं नमोऽस्ते शङ्खवर्ण नमस्तुभ्यं नमस्ते शेषमूर्तये नमस्ते रेवतीनाथ गृहाणार्घ्यं नमोऽस्ते श्रीबलरामाय नमः। इदमर्घ्यम्